ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र सन्धिप्रकरणं पठन्तः स्मः। सन्धिप्रकरणे अपि हल् सन्धिप्रकरणे अस्माकं विचारः प्रवर्तते। अस्य प्रकरणस्य अस्माकं क्रमे दशमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं वापदान्तस्य इति सूत्रस्य उदाहरणानां रूपसिद्धिं कृतवन्तः। पदान्तस्य अनुस्वारस्य यै परे परसवर्णः भवति स च विकल्पेन भवति इति अस्माभिः सूत्रार्थः विगतपाठे वापदान्तस्य इति सूत्रस्य दृष्टः आसीत्। ततः च परम् अस्माभिः तत्र गतपाठे त्वं करोषि त्वं करोषि, संयन्ता संयन्ता, संवत्सरः संवत्सरः, यं लोकम् इति उदाहरणानि साधितानि। तत्र अनुस्वारस्य अनुनासिकाः यवलाः एव भवन्ति यदा एते यवलरूपाः ययप्रत्याहारस्थाः वर्णाः परतः भवन्ति इति दृष्टम्। ततश्च मोराजीसमः क्वौ इति सूत्रं पठितम्। तस्य सूत्रस्य कुवन्ते राजतौ परे समो मस्य म एव स्यात् इति अर्थः पठितः। सम्राट् इति रूपं साधितम्। अत्र मकारस्य मकारविधानम् एव कुतः इति चेत् तस्य अनुस्वारः न प्राप्तः भवेत् इति एतदर्थम्। ततः परं हेमपरे वा इति सूत्रं पठितम्। मपरे हकारे परे मस्य म एव स्यात् इति तत्र सूत्रार्थः दृष्टः। तत्र च हमलचलने इति धातुद्वयं ज्ञातं। तत्रापि हमल इति णिजन्तस्य धातोः क्रियापदम् अस्माभिः तत्र स्वीकृतं। किं हमलयति, तत्र मकारस्य मकारादेशः एव विकल्पेन अस्माभिः हेमपरे वा इत्यनेन सूत्रेण कृतः। अतः किं हमलयति इति एकं रूपं मकारयुक्तं, नाम किम् इत्यत्र मकारयुक्तं, तस्यैव अनुस्वारयुक्तं रूपं पक्षे भवति किं हमलयति इति। ततश्च यवलपरे यवलावेति वक्तव्यम् इत्यस्य वार्तिकस्य पदच्छेदः, वार्तिकस्य अर्थः च अस्माभिः ज्ञातः। अत्र वार्तिकस्य अर्थस्पष्टतार्थं तत्र या परिभाषा पठ्यते सा परिभाषा अपि अस्माभिः पठ्यमाना अस्ति। यथासङ्ख्यमनुदेशः समानाम्। एवञ्च यथासङ्ख्यमनुदेशः समानाम् इत्यत्र ग्रन्थोक्तः विचारः, नाम व्याख्याग्रन्थोक्तः विचारः द्रष्टव्यः अस्ति। यवलपरे यवलावेति वक्तव्यम् इत्यस्य च उदाहरणानि साधनीयानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। साम्यमिह सङ्ख्यातः विवक्षितम् अनुदेशः विधानम् इति। अग्रिमापि पङ्क्तिः आरब्धा अस्ति, परन्तु तस्याः विशेषेण व्याख्यानम् इतोपि अस्माभिः कर्तव्यमस्ति इति कृत्वा इतः अग्रे वयम् इदानीं पठिष्यामः। एवञ्च
हल्सन्धिप्रकरणस्य दशमः एष पाठः प्रवृत्तः गतपाठः। तदधुना एकादशः पाठः हल्सन्धिप्रकरणस्य तत्र भवति आरब्धः। एवञ्च तत्र एकादशे अस्मिन् पाठे वयं तदेव यथासङ्ख्यमनुदेशः समानाम् इति सूत्रमादाय आदौ विचारं कुर्मः। किं तत्र उक्तं नाम समानाम् इति यदि कर्मणि षष्ठी तर्हि स्थान्यादिभिः समसङ्ख्यानां यत्र विधानं यथा एचोऽयवायावः तत्र स्थानिनः सन्ति, एचः आदेशाः सन्ति, अयवायावः इत्यादौ तत्रैव यथासङ्ख्यप्रवृत्तिः स्यात्। एवं खलु? इति नाम यत्र स्थानिनः साक्षात् श्रूयमाणाः वर्तन्ते अथवा आदेशाः अपि यत्र साक्षात् पठिताः वर्तन्ते तादृशस्थले एव तत्र यथासङ्ख्यमनुदेशः समानाम् इत्यस्य प्रवृत्तिः स्यात्। परन्तु तत्र कारणं किं कथयति, यदि समानाम् इत्यत्र कर्मणि षष्ठी आश्रीयेत। एवं खलु? यथासङ्ख्यमनुदेशः समानां कर्मणि च षष्ठी अस्माभिः कारकप्रकरणे ज्ञास्यते। कर्म च नाम किम् इत्यपि कारकप्रकरणे ज्ञास्यते सद्यः। प्रकृते कर्मणि षष्ठिविधानसामर्थ्यात् यथासङ्ख्यप्रवृत्तिनियमः अथवा यथासङ्ख्यनियमः यः अस्ति तस्य प्रवृत्तिः तत्रैव स्यात् यत्र स्थानिनः आदेशाश्च वर्तन्ते श्रूयमाणाः इति सद्यः बुद्धौ स्थापनीयं। विशेषस्तु अत्रत्यः कर्मणः ज्ञानात् परम् अपि च तत्र कर्मणि षष्ठिविधानज्ञानात् परम् अस्माभिः ज्ञातुं शक्ष्यते। एवं खलु? तर्हि कथयति अग्रे, समूलाकृतजीवेषु हन् क्रियग्रहः इत्यत्र न स्यात्। एवं खलु? नाम अत्र यथासङ्ख्यनियमः न स्यात्। कुतः? विधेयस्य णमुलः एकत्वात् इति। एवं खलु? तर्हि यद्यपि इदं यत् सूत्रं वर्तते समूलाकृतजीवेषु हन् क्रियग्रहः इति, तस्य अर्थः कः पश्यन्तु। समूल अकृत जीव इत्येतेषु शब्देषु कर्मसु उपपदेषु यथासङ्ख्यं हन् क्रियग्रह इत्येतेभ्यः धातुभ्यः णमुल् प्रत्ययः भवति। एवं खलु? नाम प्रकृते स्थानिनः न निर्दिष्टाः वर्तन्ते। एवं किल? पश्यन्तु, प्रकृते तु उपपदानि निर्दिष्टानि वर्तन्ते। कानि? त्रीणि तानि सन्ति। समूल इति, अकृत इति, जीव इति। तेषु उपपदेषु सत्सु क्रमशः एते त्रयः यदि धातवः भवन्ति, हन् धातुः, क्रियधातुः, ग्रहधातुः, अर्थात् समूल उपपदे सति हन् धातुः यदि भवति तर्हि तस्मात् णमुल् इति प्रत्ययः भवति। अकृत इति उपपदे हन् धातुः यदि भवति तर्हि तस्मात् हन् धातोः णमुल् प्रत्ययः भवति। जीव इति उपपदे यदि ग्रहधातुः भवति तर्हि तादृशात् जीवोपपदग्रहधातोः णमुल् प्रत्ययः भवति। अर्थात् समूल हन् इत्यस्मात् णमुल् प्रत्ययः भवति। समूलघातः इति उदाहरणं सिद्ध्यति। समूलघातम् इति उदाहरणं सिद्ध्यति। अव्ययं तद्भवति णमुल् प्रत्ययान्तम्। एवमेव
अकृत कृञ अकृत कृ इत्यस्मात् अणमुल् प्रत्ययः भवति अकृतकारम् इति रूपं सिद्ध्यति। अणमुल् प्रत्ययान्तम् अव्ययं च तद् भवति। एवमेव जीवग्रह इत्यस्मात् धातोः अणमुलि सति जीवग्राहम् इति रूपं भवति। तर्हि पश्यन्तु, अत्र उपपदानि त्रिसङ्ख्याकानि निर्दिष्टानि वर्तन्ते। त्रिसङ्ख्याकाः एव च धातवः अपि उपदिष्टाः वर्तन्ते, परन्तु यः विधेयः वर्तते सः तु एकसङ्ख्याकः एव वर्तते। कः विधेयः? कः वर्तते? अणमुल्। एवं खलु? नाम प्रकृते एचोयवायावः इत्यादिवत् यथासङ्ख्यत्वं न दृश्यते, किञ्चित् भेदः अस्ति। एचोयवायावः इत्यत्र एचः चतुस्सङ्ख्याकः, तेषां स्थाने ये विधेयाः वर्तन्ते, नाम येषाम् आदेशः तेषां स्थाने कर्तव्यः वर्तते, तेपि चतुस्सङ्ख्याकाः। अतः यथासङ्ख्यप्रवृत्तिः तत्र भवति। तर्हि यदि तत्र समानाम् इत्यत्र समशब्दात् षष्ठी बहुवचने या षष्ठी आश्रिता वर्तते सा षष्ठी यदि कर्मणि षष्ठी एव उच्येत तर्हि तत्र यत्र स्थानिनां श्रवणं साक्षात् जायमानं वर्तते, विधेयानाम् आदेशरूपाणामपि श्रवणं साक्षात् जायमानं वर्तते, तत्रैव यथासङ्ख्यप्रवृत्तिः स्यात्। यत्र तु स्थानिनः न सन्ति, यथा समूलाकृतजीवेषु हन्क्रियरहः, प्रकृते उपपदानि सन्ति, त्रिसङ्ख्याकानि धातवः सन्ति, त्रिसङ्ख्याकाः, परन्तु यः विधेयः अस्ति सः त्रिसङ्ख्याकापन्नः सः त्रिसङ्ख्याकः नास्ति, सः तु एकः एव अस्ति। सः कः? अणमुल् इति। तर्हि यत्र विधेयेन सह उपपदानां वा धातूनां वा तत्र सङ्ख्यासाम्यत्वं नास्ति, यथासङ्ख्यत्वं नास्ति, तत्र असौ नियमः न प्रवर्तेत। कः? यथासङ्ख्यनियमः। तर्हि यत्र विधेयः एकसङ्ख्याकः परन्तु नाम स्थानिनि न वर्तन्ते, स्थानिवर्णाः न वर्तन्ते, आदेशवर्णाः अपि न सन्ति, भिन्नः एव विषयः वर्तते, अर्थात् उपपदानि अपि च तेषु उपपदेषु ये च धातवः वर्तन्ते तेषु अपि यदि यथा सङ्ख्यत्वं समानसङ्ख्यत्वं यदि तत्र उपस्थितं वर्तते, तत्रापि एषः यथासङ्ख्यनियमः उपस्थितः भवतु। एतदर्थं प्रकृते समानाम् इत्यत्र कर्मणि षष्ठी न वक्तव्यः। तर्हि तत्र का षष्ठी वक्तव्या तदग्रे कथयति। अतः समानाम् इति सम्बन्धसामान्ये षष्ठी, अतः सामान्येन सम्बन्धषष्ठी अत्र वक्तव्या। तेन स्थानिनः अपेक्षिताः एव स्युः इति नास्ति। तत्र स्थानिषु सत्सु तद्योगे यधातवः अपेक्षिताः वर्तन्ते तेऽपि यदि तावत् सङ्ख्याकः एव वर्तन्ते यावत् सङ्ख्याकाः स्थानिनः वर्तन्ते, विधेयः भवतु नाम एकसङ्ख्याकः, तथापि स्थानिनां तत्र उपपदानां अपि च धातूनां समानसङ्ख्यात्वेन तत्रापि सम्बन्धं पुरस्कृत्य यथासङ्ख्यनियमः उपस्थितः भवतु। एतदर्थम् अत्र सम्बन्धषष्ठी वक्तव्या। नाम स्थानिनः यत्र न सन्ति तत्र अपि एषः नियमः प्रवर्तताम्। एतदर्थं सम्बन्धषष्ठी अत्र वक्तव्या इत्यर्थः। समूलाकृतहन्क्रिय इत्यादिषु समूलाकृतजीवेषु हन्क्रियग्रहः इत्यादिषु स्थानिनः न सन्ति, यथा एचोयवायावः इत्यत्र स्थितिः वर्तते।
एतावत्तु वयं बुद्धौ अत्र स्थापयितुं शक्नुयाम यत् यत्र स्थानिनः आदेशाश्च साक्षात् श्रूयमाणाः वर्तन्ते तत्रैव यथासङ्ख्यनियमः न प्रवर्तते, परन्तु यत्र अनयोः श्रवणं नास्ति, परन्तु यथा हन्क्रिय इत्यादिषु समूलाकृत इत्यादिषु तत्र उपपदानि वर्तन्ते, अपि च तद्योगे के धातवः सन्ति तेषामेव च निर्देशः समानसङ्ख्यात्वेन वर्तते। अतः तत्रापि यथासङ्ख्यनियमस्य प्रवृत्तिः समानामिति सम्बन्धषष्ठिम् आश्रित्य तत्र उच्यते। सम्बन्धषष्ठ्याः आश्रयणेन तु तत्र एचोयवायावः इत्यत्रापि स्थानिनाम् आदेशानां च मिथसम्बन्धवशात् यथासङ्ख्यनियमस्य प्रवृत्तिः भविष्यति। समूलाकृतजीवेषु हन् क्रियग्रहः इत्यत्रापि तत्र नाम सम्बन्धषष्ठी आश्रयणेन सम्बन्धषष्ठ्याः आश्रयणेन यथासङ्ख्यनियमस्य प्रवृत्तिः भविष्यति। एवं किल। कथयति एवञ्च समूलाद्युपपदानाम् इतोपि स्पष्टीकुर्वन् कथयति समूलाद्युपपदानां नाम अस्मिन् सूत्रे समूलाकृतजीवेषु इत्यत्र हनादिधातूनां च समसङ्ख्यानाम् उपादानेन नाम समसङ्ख्याः तत्र पठिताः ते इति कृत्वा एकस्य प्रत्ययस्य विधिरपि समसङ्ख्याकसम्बन्धी विधिः एव इति तत्रापि यथासङ्ख्यप्रवृत्तिर्निर्बाधा। नाम विधेयः एकः भवतु नाम, परन्तु सः एक एव प्रत्ययः त्रिः विधानं भजते खलु। नाम एकवारं समूल उपपदे सति हन् धातोः भविष्यति सः णमुल्, ततः अकृत उपपदे सति क्रियधातोः भविष्यति सः णमुल्, ततः जीव उपपदे सति ग्रहधातोः भविष्यति सः णमुल्। अतः सम्बन्धषष्ठ्याः आश्रयणेन तत्र यदि क्वचित् स्थानिनः न वर्तन्ते साक्षात् विधेयः नाम तत्र उपपदानि अथवा तत्सम्बद्धाः धातवः तावत् सङ्ख्याकाः धातवः, प्रत्ययः तु एकः एव वर्तते, तत्र यथासङ्ख्यनियमः न प्रवर्तते इति न शङ्कनीयम्। तत्र तस्य एकस्य विधेयस्यापि त्रिः प्रवृत्तिः भविष्यति, नाम त्रिषु उदाहरणेषु प्रवृत्तिः भविष्यति एतेन। सः णमुल् एकः यः श्रूयमाणः अस्ति सः अपि यथासङ्ख्यत्वनियमं प्राप्स्यति अथवा यथासङ्ख्यव्यवस्थायाम् अन्तर्भविष्यत्येव। एवं किल। अतः अयं कश्चन विशिष्टः विचारः अत्र उपस्थापितः। यावत् शक्यम् अस्माभिः श्रुतः अवगन्तुं प्रयासः कृतः। अग्रे तु उक्तमेव यत् तत्र कर्मषष्ठिविधानानन्तरं कर्मादिज्ञानानन्तरं यतः कारकविषयः महान् विषयः, तत्र कर्म एकविधमेव नास्ति। पुनः कर्मणि षष्ठीविधानम् अपि तत्र तस्य परिज्ञानाय अपि तत्र विशिष्टः क्रमः कश्चन ज्ञातव्यः भवति। नाम समग्रं प्रकरणमपि आदाय षष्ठीप्रकरणमपि आदाय तत्र चिन्तनं कर्तव्यं भवति। षष्ठीप्रकरणमेव न, समग्रं तत्र कर्मप्रपञ्चमपि बुद्धौ स्थापनीयं भवति। अतः सद्यः अत्र श्रवणम् अस्माभिः कृतं, यावत् व्याख्यातुः अनुसारं तावत् अलम्। यद्यपि मूले अयं विषयः नोक्तः, परन्तु स्पष्टतार्थं व्याख्यात्रा प्रस्तुतः। कर्मणि षष्ठीविधानद्वारा सीमितेषु एव स्थलेषु तत्र यथासङ्ख्यनियमः प्रवर्तते, तत् कथं प्रवर्तते इति यदि नापि अवगतं तर्हि एतावत्तु अस्माभिः निश्चयेन अवगतमेव किम्
अवगतं स्यादेव किं यत् यत्र साक्षात् स्थानिनाम् आदेशानां च विषयः वर्तते तत्रैव यथासङ्ख्यनियमः प्रवर्तते इति न, यत्र समसङ्ख्याकानि उपपदानि समसङ्ख्याकाश्च तत्सम्बद्धाः धातवः केवलम् इदमेव न, एतद् अतिरिच्य अन्यविधमपि स्थलं तत्र भवितुम् अर्हति अग्रिमेषु प्रकरणेषु। अतः तत्र सर्वत्रापि यत्र समसङ्ख्याकाः केचन अपि उपस्थिताः वर्तन्ते तत्र यथासङ्ख्यनियमः प्रवृत्तः भवति। तत्र स्थानिनः अथवा आदेशः एव अपेक्षिताः वर्तन्ते इति नास्ति। किञ्च क्वचित् युक्त्या अपवादाः अपि अस्माभिः पठिष्यन्ते अस्मिन् विषये इत्यपि स्मर्तव्यम्। नाम क्वचित् स्थानिनः अपि तावन्तः एव सन्ति, आदेशाः अपि तावन्तः एव सन्ति, अथवा उपपदानि अपि तावन्त्येव वर्तन्ते, तद्योगे विद्यमानः धातवः अपि तावन्तः एव वर्तन्ते। एतादृश्यां सर्वविधायामपि स्थितौ कदाचित् यथासङ्ख्यनियमस्य अप्रवृत्तिः अपि अस्माभिः अग्रे द्रक्ष्यते, परन्तु तादृशी अप्रवृत्तिः तु अपवादभूता क्वाचित्की एव, नाम क्वचिदेव द्रक्ष्यते, सर्वत्र न। तत्रापि व्याख्यानं युक्तिः प्रामाण्यं च पुरस्कृत्य एव प्रतिपादयिष्यते। एवं तु न। सार्वत्रिकः नियमः तु अयमेव यथासङ्ख्यमनुदेशः समानाम् इति। सम्यक्। तदाह किमाह समसम्बन्धी विधिरिति। मूले पश्यन्तु, समसम्बन्धी विधिः यथासङ्ख्यं स्यात्। अत एव सम्बन्धषष्ठ्याः आश्रयणेन एव तत्र सूत्रार्थे पश्यन्तु, समसम्बन्धी विधिः, समसम्बन्धः यस्य विधेः वर्तते सः विधिः समसम्बन्धी विधिः। एवं खलु? समानविधिः सा च तच्च साम्यं सङ्ख्यागतम् इत्युक्तमेव। सम्यक् उच्यते यथासङ्ख्यं स्यात्, नाम सङ्ख्याक्रमम् अनतिक्रम्य स्यात्, नाम सङ्ख्यायाः अन्तःसम्बन्धम् आदाय एव प्रवर्तेत इति। प्रथमः चेत् स्थाने तर्हि प्रथमः एव आदेशः, द्वितीयश्चेत् स्थाने तर्हि द्वितीयः एव आदेशः, तृतीयश्चेत् स्थाने तर्हि तृतीयः एव आदेशः। एवं प्रथमं यदि उपपदं तर्हि तद्योगे प्रथमः एव धातुः, द्वितीयं यदि उपपदं तर्हि तद्योगे द्वितीयः एव धातुः, तृतीयं यदि उपपदं तर्हि तद्योगे तृतीयः एव धातुः। इत्येवं यथासङ्ख्यं प्रवर्तितव्यं, सङ्ख्याम् अनतिक्रम्य यथासङ्ख्यम्, अथवा सङ्ख्यागतसम्बन्धम् अनतिक्रम्य यथासङ्ख्यम् इति तत्र अस्माभिः तस्य विग्रहः उक्तः एव। अग्रे किं कथयति व्याख्याता तत् पश्यामः। यथासङ्ख्यशब्देन अत्र प्रथमद्वितीयत्वादिरूपाः सङ्ख्याघटितधर्माः विवक्षिताः। सङ्ख्याशब्देन नाम एषा प्रथमसङ्ख्या, एषा द्वितीयसङ्ख्या, एषा तृतीयसङ्ख्या इत्यादि प्रथमत्वं, द्वितीयत्वं, तृतीयत्वम् इत्यादिरूपाः सङ्ख्याघटित कश्चन धर्माः भवन्ति खलु, ते धर्माः एव विवक्षिताः। कथयति ताम् अतिक्रम्य यथासङ्ख्यं, नाम तादृशसङ्ख्यागतप्रथमत्वद्वितीयत्वतृतीयत्वादिनियमाः ये वर्तन्ते तान् नियमान् अनतिक्रम्य यथासङ्ख्यम् इत्युच्यते। एवं किल? ततश्च एचोयवायावः इत्यादिषु प्रथमस्य स्थानिनः प्रथमः आदेशः उक्तमेव खलु पूर्वं, द्वितीयस्य द्वितीयः इत्येवं क्रमेण स्थान्यादेशतन्निमित्तादीनां समसङ्ख्यानां क्रमेण अन्वयः प्रतिपत्तव्यः इति फलितम्। प्रतिपत्तव्यः नाम निश्चेतव्यः, नाम प्रथमस्य स्थानिनः प्रथमः आदेशः, द्वितीयस्य द्वितीयः, तृतीयस्य तृतीयः, चतुर्थस्य चतुर्थः इति विषयः अस्माभिः पूर्वं
श्रुत एव ज्ञातः एव, अतः अस्याः पङ्क्तेः समन्वयनाय नास्ति क्लेशः। प्रतिपत्तव्यः नाम निश्चेतव्यः, प्रतिपत्तिः नाम निश्चितिः। सम्यक्। तर्हि किमर्थम् एतत् सर्वम् आरब्धं वर्तते? प्रकृते आवश्यकता वर्तते एतादृशनियमस्य। तदेव कथयति प्रकृते नाम, प्रकृते नाम क्व यवलपरे यवलाः वेति वक्तव्यम् इति। प्रकृते यपरे हकारे परे मकारस्य यकारः नाम तादृशः हकारः यदा परतः भवति, यस्मात् परतः प्रथमः यकारः भवति, तदा तस्य मकारस्य स्थाने प्रथमः यकारः एव आगमिष्यति। यतः पश्यन्तु, प्रकृते ये विधेयाः वर्तन्ते तेपि त्रिसङ्ख्याकाः वर्तन्ते। यवलपरे यवलाः वेति वक्तव्यं। केषां विधानं कर्तव्यं? यवलानां विधानं कर्तव्यम्। यानि निमित्तानि सन्ति तानि अपि त्रिसङ्ख्याकानि एव वर्तन्ते। हकारात् परतः यकारो वा भवतु, वकारो वा भवतु, लकारो वा भवतु इति खलु उच्यते। अतः यथासङ्ख्यमनुदेशसमानामिति नियमः तत्र उपस्थितः भवति इत्यर्थः। अतः कथयति किं, पुनः पश्यन्तु, प्रकृते च यपरके हकारे परे मकारस्य यकारः एव। अग्रे कथयति वपरके वः, अर्थात् वपरके हकारे परे मकारस्य वः भवति नाम वकारः भवति इत्यर्थः। अग्रे लपरके लः, अर्थात् लपरके हकारे परे नाम हकारात् परतः यदा लकारः भवति तदा मकारस्य स्थाने लकारः एव भवति इत्यर्थः इति सिद्ध्यति। नाम वार्तिकस्य इत्यसौ अर्थः सिद्धः भवति इत्यर्थः। सम्यक्। एवञ्च तत्र उदाह्रियते। तद् एतावत् प्रतिपाद्य ततः अधुना अग्रे उदाहरणानि प्रस्तौति व्याख्याता। कियं ह्य इति मूले पश्यन्तु। कियं ह्यः इति एकम् उदाहरणं, किं ह्यः इति च अपरम् उदाहरणं। कथयति मस्य यत्वे रूपम्, अर्थात् मकारस्य यकारविधाने सति इदं रूपं लभ्यते। कथयति ह्यः इति अव्ययम्। तत्र स्थितिः का भवति? किं ह्यः। तत्र मकारः यः वर्तते तस्य मकारस्य स्थाने यवलपरे यवलावेति वक्तव्यमित्यनेन यकारादेशः स च अनुनासिकः एव यकारः आयाति। यतः मकारः स्थानी प्रकृते अनुनासिकः वर्तते, अतः तस्य स्थाने यकारस्य यङ् इति अनुनासिकभेदः एव उपस्थितः भवति। अतः कियं ह्यः इति एकः प्रयोगः सिद्ध्यति। कः अर्थः? नाम अग्रे कथयति ह्यः इति अव्ययम्। नाम अव्ययं तद्भवति अव्ययप्रकरणे अथवा तत्र स्वरादिषु चादिषु वा तस्य अस्माभिः पाठः द्रष्टुं शक्यते, अथवा अग्रे तद्विषये चर्चा भविष्यति। कथयति पूर्वेद्योरित्यर्थः। नाम गतदिवसः यः भवति तस्य गतदिवसस्य कथनाय इदम् अव्ययम् उपयुज्यते। किं ह्यः।
तस्यैव अन्यदपि अव्ययं भवति, तस्य पर्यायशब्दः कः? पूर्वेद्युः इति। अस्तु, इति तु ह्यः शब्दस्य, ह्यः इति अव्ययस्य अर्थः उक्तः। अग्रे यत्वाभावे मोनुस्वारः, नाम यवल्परे यवला वेति वक्तव्यम् इति विकल्पेन खलु सा व्यवस्था, अतः तदभावे तत्र अनुस्वारो भवति। अतः किं ह्यः इति पक्षे रूपं भवति। नाम कस्यचित् वाक्यस्य अंशः एषः पदद्वयात्मकः। तत्र वाक्यप्रयोगः इत्थं कर्तुं शक्यते। किं ह्यः भवान् नगरं गतवान्? किं ह्यः भवान् दूरदर्शनं दृष्टवान्? अथवा कियं ह्यः भवान् दूरदर्शनं दृष्टवान्? एवं किमपि तत्र सन्धिकार्यं वाक्येषु लेखने वा उच्चारणे वा कर्तुं शक्नुमः। विकल्पः अस्ति सन्धिकार्यस्य। इदानीं एतावता अस्माभिः हकारात् परतः यदा यकारः भवति तदा मकारस्य यकारः भवति इति पठितम्। इदानीं हकारात् परतः यदा वकारः भवति तदा मकारस्य स्थाने वकारः एव भवति इत्यस्य उदाहरणम् अग्रे किं? किवं फलयति। तत्र पूर्वमुक्तं खलु हेमपरेवा इत्यस्य उदाहरणकथनसमये धातुद्वयमुक्तम् आसीत्। पश्यन्तु, ह्वल ह्मल चलने, तत्र तु ह्मल इति धातोः एव अपेक्षा आसीत्, परन्तु इदानीं तत्र द्वितीयः यः धातुः नाम प्रथमः यः धातुः पठितः ह्वल, तस्य अपेक्षा अत्र वर्तते ह्वलचलने। तर्हि तत्र तस्य उदाहरणं, तस्य क्रियापदं भवति णिजन्तं। यथा ह्मलयति इति खलु साधितं पूर्वं, तद्वद् ह्वलयति इति रूपं सिद्ध्यति। तर्हि तत्र उदाहरणं स्थितिः कथं? किं ह्वलयति इति। किं ह्वलयति इत्यत्र कथयति अग्रे व्याख्याता मत्स्यवत्वम्, अर्थात् यवलपरे यवलावेति वक्तव्यम् इत्यनेन मकारस्य वकारादेशः सः च उच्चारणस्थानसाम्यात् अनुनासिकः एव भवति वकारस्य सवर्णी। एवं खलु? अतः तत्र किवं फलयति इति एकं रूपम् अनुनासिकवकारयुक्तं, पक्षे किं ह्वलयति इति अनुस्वारयुक्तं रूपमपि भवत्येव। ह्वल् चलने णिच् इति पूर्वम् उक्तमेव, नाम णिजन्तः धातुः एषः। समीचीनम्। इदानीं हकारात् लकारे परतः मकारस्य लकारादेशस्य उदाहरणं पश्यामः। तदेवं किं? किलं ह्लादयति इति। स्थितिः का? किं ह्लादयति इत्यवस्थायां यः मकारः अस्ति तस्य मकारस्य स्थाने लकारः अनुनासिकः यवलपरे यवलावेति वक्तव्यम् इत्यनेन भवति। कथयति खलु मत्स्यलत्वम्, स च स्थानसाम्यात् अनुनासिकः एव आगत्य तिष्ठति। अतः किलं ह्लादयति इति एकं रूपं। पक्षे यत्र लत्वं न भवति तत्र अनुस्वारः एव, किं ह्लादयति इति। कथयति ह्लादि सुखे च ईदित् धातुः, तस्य णिजन्तः प्रयोगः एषः। कः? ह्लादति, ह्लादयति, अणिजन्तस्तु ह्लादते इत्येवं तत्र रूपं भवति। सम्यक्। इति इमानि उदाहरणानि यवलपरे यवलावेति वक्तव्यम् इत्यस्य वार्तिकस्य। किञ्च यथासङ्ख्यमनुदेशस्समानाम् इत्यस्याः परिभाषायाः अपि इमानि उदाहरणानि भवितुम् अर्हन्ति। यद्यपि अस्याः परिभाषायाः तु नाम एतत् परिभाषासम्बद्धानि उदाहरणानि तु इमान्येव इति न,
अन्यानि अपि तत्र बहूनि सन्ति। तत्र तत्र अस्माभिः प्रवृत्तिः दृष्टा एव अग्रेपि प्रायशः सर्वस्मिन्नपि प्रकरणे कदाचित् यथासङ्ख्यमनुदेशः समानाम् इति नियमस्य अपेक्षा स्यात्। भवतु एतावान् विशेषः एतद्वार्तिकगतः यथासङ्ख्यमनुदेशः समानाम् इति सूत्रगतश्च सम्पन्नः। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अष्टाध्याय्याम् इतः पूर्वं हेमपरे वा इति सूत्रं पठ्यते। तत्रैव वस्तुतः इदं वार्तिकमपि पठितं। यवलपरे यवलावेति वक्तव्यम्। इदानीम् अग्रिमं सूत्रं साक्षात् ततः अग्रिमं सूत्रं भवति न परे नः इति। समीचीनं। सूत्रे द्वे पदे स्तः। एकं पदं न परे इति सप्तमी विभक्तेः एकवचनं भवति। नः नः इति प्रथमान्तं भवति। तत्र हे इति वेति म इति चानुवर्तते। व्याख्याता कथयति अर्थात् हेमपरे वा इत्यस्मात् सूत्रात् हे इति अपि च वा इति अनुवर्तते। सम्यक्। अपि च मः मः इति षष्ठ्यन्तं कुतः मोनुस्वारः इत्यस्मात् च अनुवर्तते इत्यर्थः। समीचीनम्। अग्रे उच्यते नः परः यस्मादिति विग्रहः। क्व अत्र न परे इत्यस्य पश्यन्तु। आदौ अस्माभिः मपरः हकारः स्वीकृतः। कुत्र? हेमपरे वा इत्यत्र। तदनन्तरं यपरः हकारः, वपरः हकारः, लपरः हकारः स्वीकृतः। क्व? यवलपरे यवलावेति वक्तव्यम्। इदानीं वयं नपरं हकारं स्वीकरिष्यामः। उदाहरणे। समीचीनम्। अतः नः परः यस्मात् इति विग्रहः। स च तच्च पदं किं न परे इति पदं कस्य विशेषणं भवति इति चेत् हकारे अथवा हे इत्यस्य विशेषणं भवति। समीचीनम्। अतः सूत्रार्थं पश्यन्तु। न परे हकारे इत्यादिना। एवं खलु? तत् सूत्रार्थं पश्यन्तु। न परे हकारे परे मस्य नः स्याद्वा इति। नाम तादृशः नाम म वर्णात् परतः तादृशः हकारः यदि भवति, यस्मात् हकारात् परतः नकारः भवति, तर्हि तस्य न वर्णस्य स्थाने क्षन्तव्यः म वर्णस्य स्थाने नकारादेशः भवति। एतेन नत्वम् इदानीं तत्र मकारस्य स्थाने विधीयमानं वर्तते। समीचीनम्। उदाहरणं किन् हनुते। तत्र मूलस्थितिः का? किम् मकारान्तः किम् हनुते। तर्हि तत्र पश्यन्तु। हनुते इति क्रियापदे हकारः अस्ति। किं हनुते इत्यत्र मकारात् परतः हकारः लब्धः। ततः परतः नकारोऽपि दृश्यते। अतः सूत्रस्य याः अपेक्षाः वर्तन्ते ताः सर्वाः अपि अत्र वर्तन्ते। अतः यः मकारः तस्य मकारस्य स्थाने नकारः भवति। अतः किन् हनुते इति एकं रूपम्। एषा व्यवस्था विकल्पेन अतः पक्षे किं हनुते अर्थात् अनुस्वारोऽपि भवति मकारस्य। अतः किं हनुते इति रूपं सिद्ध्यति। तत्र व्याख्याता
हनुते इत्यत्र कः धातुः कः च अर्थः इति तत्र कथयति। हनुम् अपनयने, अपनयनार्थे अयं धातुः। अग्रे कथयति मस्य नत्वे रूपं तदभावे मोनुस्वारः। नाम नत्वपक्षे किन् हनुते इति रूपं, नत्वाभावपक्षे तु अनुस्वारः भवत्येव इति उक्तमेव। सम्यक्। इमानि सर्वाणि अपि कस्यचित् वाक्यस्य भागभूतानि उदाहरणानि सन्ति। अतः कस्मिंश्चित् वाक्ये प्रसङ्गानुरोधेन सन्दर्भानुरोधेन वा एतेषां सन्धियुक्तानां पदानाम् अपि सत्सु सर्वेषु निमित्तेषु प्रयोगं कर्तुं शक्नुमः। समीचीनम्। इति नपरे नः इति सूत्रगतः विशेषः सम्पन्नः। क्रमशः एव अस्ति गच्छन् ग्रन्थकारः, अतः तत्र अधुना अग्रिमं सूत्रं वयं पठिष्यामः। साक्षात् अग्रिमम् 28तमं सूत्रं भवति। तस्मिन् तृतीये पादे एव अष्टमाध्यायस्य किं गणोः कुक्टुक्षरी इति, एवं किल। अतः तत्र उच्यते, पदच्छेदः द्रष्टव्यः। गणोः एवं किल, ङच णच ङणु तयोः गणोः षष्ठी विभक्तिः अस्ति, द्विवचनं च अस्ति। कुक् टुक् कुक् च टुक् च इति समाहारद्वन्द्वः वक्ष्यते, व्याख्यात्रापि वक्ष्यते। कुक् च टुक् च कुक् टुक् समाहारद्वन्द्वे नपुंसकलिङ्गं भवति, एकवचनमेव च भवति इति अस्माभिः सामान्येन श्रुतं पूर्वं ज्ञातं। विशेषस्तु द्वन्द्वसमासप्रकरणे ज्ञास्यते। सम्यक्। ततः शरि, शरि इति शर् इति तत्र शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। ङोः इत्यत्र स्थानषष्ठी नास्ति। नाम तयोः स्थाने एषः कुक् वा टुक् वा न भवति, परन्तु तयोः सम्बद्धः कौचन आगमौ एतौ स्तः। नाम ङणोः सम्बद्धौ एतौ कौचन आगमौ स्तः। अतः स्थानषष्ठी यत्र नास्ति। विशेषस्तु सूत्रार्थं दृष्ट्वा उदाहरणानि च दृष्ट्वा अस्माकं स्पष्टः भविष्यति। अस्तु, पदच्छेदः दृष्टः, व्याख्याता किं कथयति तत् पश्यामः। कथयति हेमपरे वा इत्यतः वा इत्यनुवर्तते। अग्रे कुक् च टुक् च इति समाहारद्वन्द्वः, अयं विषयः उक्तः। आगमौ इति नाम सूत्रार्थः द्रष्टव्यः। ङकारणकारयोः नाम ङ इति व्यञ्जनं यत् अनुनासिकं कवर्गपञ्चमं, ण इति च व्यञ्जनं यत् अनुनासिकं टवर्गपञ्चमं, तयोः ङकारणकारयोः कुक् टुक् आगमौ स्तः, परन्तु विकल्पेन वा स्तः इत्युक्तं। परन्तु ताभ्यां परतः यदि शर् प्रत्याहारस्थः वर्णः भवति तदा एव, एवं किल। ङकारात् परतः शर् प्रत्याहारस्थः वर्णः अपेक्षितः। एवमेव णकारादपि परतः शर् प्रत्याहारस्थः एव वर्णः अपेक्षितः। तदा अनयोः कुक् टुगागमौ
भवतः। नाम अत्रापि यथासङ्ख्यनियमः वर्तते, वक्ष्यति व्याख्याता। पश्यन्तु, आगमौ इति नाम आगमौ इति अर्थः कुतः लब्धः? सूत्रे तु आगमशब्दः न प्रयुक्तः, न च अनुवृत्त्या लभ्यते। तर्हि तत्र उच्यते एतच्च, नाम आगमौ इति अर्थः यः लब्धः सः अर्थः आद्यन्तौ टकितौ इति लभ्यम्। एवं खलु, टित्कितौ यस्योक्तौ तस्य क्रमात् आद्यन्तावयवौ स्तः इति। टित्करणेन तेषां तत्र आगम, नाम तौ आगमत्वेन तिष्ठतः इति आद्यन्तौ टकितौ इति परिभाषया ज्ञायते। सा च परिभाषाप्रकरणे अस्माभिः सोदाहरणं व्याख्याता एव। सम्यक्। अग्रे कथयति, यथासङ्ख्यपरिभाषया ङकारस्य कुक् पश्यन्तु, इदानीं प्रकृते उपपदमपि नास्ति, स्थानी अपि नास्ति, एवं खलु। आगमिनौ स्तः, ङकारः कश्चन आगमी वर्तते, आगमः अस्य अस्ति इति आगमी, एवं खलु। कः अस्ति प्रथमः आगमी? ङकारः। द्वितीयः आगमी कः? णकारः। अतः प्रकृते द्वौ आगमिनौ स्तः, तयोः यौ द्वौ आगमौ भविष्यतः, तौ अपि द्वौ स्तः। अतः प्रकृते स्थानी नास्ति, आदेशोऽपि नास्ति, सम्यक्। किमपि उपपदं नास्ति, उपपदसंनियोगे कश्चन धातुरपि नास्ति। प्रकृते तु आगमिनौ द्वौ स्तः, तद्योगे आगमौ यौ भविष्यतः तौ अपि द्वौ स्तः। अतः एतादृशस्थले अपि यथासङ्ख्यमनुदेशः समानाम् इति परिभाषा उपतिष्ठते। तत्र समानाम् इति षष्ठ्याः आश्रयणेन, सम्बन्धषष्ठ्याः आश्रयणेन, सम्यक्। अतः कथयति, यथासङ्ख्यपरिभाषया ङकारस्य कुक्, णकारस्य च टुक्, एवं किल। कथयति, उभयत्र ककारः इति, नाम उभयत्रापि ककारस्य इतसंज्ञा भवति। उकारः उच्चारणार्थः। उकारः तु उच्चारणसौकर्याय उच्चारितः वर्तते, वस्तुतः सः नास्ति इत्येव। किम् अवशिष्यते? कुकः क इति व्यञ्जनं, टुकश्च ट इति व्यञ्जनम् अवशिष्यते। सम्यक्। इदानीं यानि रूपाणि अग्रे साधनीयानि वर्तन्ते, तत्र स्थितिम् आदौ पुरस्कृत्य स्थितिं विलिख्य ततः अग्रिमं विचारं प्रवेशयिष्यति अस्मान् व्याख्याता। किमुच्यते? प्राङ् षष्ठः, सुगण षष्ठः इति स्थिते। नाम ङकारस्य णकारस्य च सम्बद्धम् उदाहरणद्वयं युगपत् स्वीकृतं व्याख्यात्रा। एवं किल। तर्हि प्राङ् इत्यत्र ङकारम् अन्ते पश्यामः, ततः परतः शरप्रत्याहारस्थः वर्णः अपि अस्ति। कः सः? ष इति। एवं सुगण इत्यत्र अन्ते णकारं पश्यामः, ततः परतः शरप्रत्याहारस्थः वर्णः अपि अस्ति। कः सः? षकारः। सम्यक्। कथयति, यथाक्रमं कुकिटुकि च, ङकारस्य कुगागमः, णकारस्य च टुकागमः। अतः का स्थितिः जायते? प्राङ् क् षष्ठः, एवं किल। सुगण ट षष्ठः, यथा उभौ आगमौ कितौ स्तः, अतः कित्वात् अन्तावयवौ भविष्यतः भवतः।
सम्यक्। अतः गकारात् गकारस्य अन्ते एव आगत्य स्थास्यति क, णकारस्य च अन्ते एव आगत्य स्थास्यति ण इति। सम्यक्। अस्तु, तर्हि प्राङ् षष्ठः सुगण ट षष्ठः इति स्थितिः लब्धा। कथयति अग्रे, तयोः पूर्वावयवत्वेन पदान्तत्वात् जष्ट्वम् आशङ्क्याः। सम्यक्। आगमौ यस्य विहितौ भवतः तस्य एव अवयवरूपिणौ भवतः अथवा तस्य एव अवयवत्वेन स्थास्यतः, तस्मात् पृथक् न भवतः। तद्विषये परिभाषा अपि काचित् अस्ति, भवन्तः अग्रे श्रोष्यन्ति। तद्ग्रहणेन गृह्यन्ते। नाम आगमाः यस्य विहिताः तद्ग्रहणेनैव गृह्यन्ते, तेषां पृथक्तया तस्मात् शब्दात्, नाम यस्य ते उक्ताः भवन्ति तस्मात् शब्दात् पृथक् अस्तित्वं तेषां नैव गृह्यते इति। अतः तत्रुच्यते तयोः पूर्वावयवत्वेन पदान्तत्वात् जष्ट्वम् आशङ्क्याः। नाम पूर्वावयवत्वेन पदान्तत्वम् अस्ति। इदानीं नाम प्राङ् इति एकं पदमस्ति, षष्ठः इति एकं पदमस्ति। प्राङ् इत्यस्य गुगागमः कृतः चेत् तर्हि प्राङ्क् इति इदानीम् एतत् पदम् इदानीं ककारान्तं सम्पन्नम्। एवमेव सुगणषष्ठः इत्यत्र सुगण इति एकं पदं, षष्ठः इति द्वितीयं पदं, सुगण इत्यत्र टुगागमः कृतश्चेत् सुगणट् इदानीम् इदं पदं टकारान्तं सम्पन्नम्। तर्हि ककारान्तस्य प्राङ्क् इत्यस्य टकारान्तस्य च सुगण्ट् इत्यस्य च पदस्य अन्ते तत्र झलवर्णः लब्धः। क झल प्रत्याहारे अन्तर्भवति खलु इति चेत् भवति, ट झल प्रत्याहारे अन्तर्भवति खलु इति चेत् भवति। तर्हि कथयति तयोः पूर्वावयवत्वेन, नाम अनयोः पदयोः अवयवत्वेन एतौ स्तः इति कृत्वा पदान्ते लब्धौ। तर्हि पदान्तत्वात् जष्ट्वमाशङ्क्याः, नाम प्रकृते झलां जश्झषि इत्यनेन जष्ट्वं स्यात्। जष्ट्वं यदि स्यात् तर्हि तकारस्य दकारः स्यात्, प्राङ् षष्ठः, टकारस्य डकारः स्यात्, सुगण् षष्ठः, तत्तु नापेक्षितः। तर्हि जष्ट्वम् अत्र भवति वा न वा, तदर्थं कथं निर्णेतव्यं, तदर्थम् अग्रे कथयति। किं कथयति, कुक्टुकोरिति मूले पश्यन्तु। कुक्टुकोः असिद्धत्वात् जष्ट्वं न इति। एवं खलु, नाम जष्ट्वविधायकं यत् शास्त्रं तच्छास्त्रदृष्ट्या कुक्टुकौ एव न तत्र स्तः। कुतः, पूर्वत्रासिद्धं त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति। तर्हि द्वयोः मध्ये कतरत् शास्त्रं पूर्वशास्त्रं कतरत् च शास्त्रं परशास्त्रं त्रिपाद्यां वर्तते इति ज्ञानम् अपेक्षितम् अस्ति कुक्टुकोः असिद्धत्वात् जष्ट्वन्न इति सिद्धान्तपङ्क्तेः अवगमनाय। तर्हि तत्र वयं पश्यामः, जष्ट्वविधायकं शास्त्रं झलाञ्जषोन्ते इति यत्, तत्तु अष्टमाध्यायस्य द्वितीयपादे वर्तते, 29 सूत्रम्। कुक्टुगागमविधायकं च यत् शास्त्रं गणोः कुक्टुक्षरी, तत्तु अष्टमाध्यायस्य तृतीयपादे वर्तते, 28 सूत्रम्। एवं खलु, तर्हि पूर्वशास्त्रं जष्ट्वविधायकं, परशास्त्रं कुक्टुगागमविधायकम्। अतः जष्ट्वस्य दृष्टौ एतौ कुक्टुगौ एव न स्तः। तर्हि तस्य दृष्टौ एतौ कुक्टुगौ एव यदि न स्तः, तर्हि कस्य जष्ट्वं कर्तव्यम्,
आकाशस्य कर्तव्यं वा अथवा अथवा शशसिंहस्य कर्तव्यं वा अथवा वन्ध्यासुतस्य कर्तव्यं वा तद्दृष्टौ तु ते न सन्ति एव, सः न जानाति कः कुक् कः टुक् इति जष्ट्वविधायकं सूत्रं न जानाति। अतः प्रकृते कुक्टुकोः अनन्तरं जष्ट्वशङ्का तु न कर्तव्या। तर्हि पश्यन्तु सूत्रकारेण कियत् चिन्तनं कृत्वा इदं शब्दानुशासनम् उपनिबद्धं स्यात्। धन्यः ऋषिः, धन्या च अस्माकं ऋषिपरम्परा, ज्ञानपरम्परा एषा। भवतु तर्हि अधुना क्व स्मः? आगमौ कृतौ स्तः, प्राङ् षष्ठः सुगुण् षष्ठः इत्यवस्थायां स्मः। ततः तत्र अग्रे वार्तिकम् इदानीम् एकं पठ्यते। तद् वार्तिकम् इत्थं भवति। चयो द्वितीया शरिपौष्करसादेरिति वाच्यम्। वार्तिकस्य पदच्छेदः आदौ द्रष्टव्यः। चयः षष्ठीविभक्तेः एकवचनं भवति चै इति यकारान्तस्य शब्दस्य प्रत्याहारः सः। खपछठथ च्यटत च्य च अस्य चकारादारभ्य तदेव कपै इत्यस्य यकारानुबन्धेन अयं प्रत्याहारः सिद्धः भवति। अत्र के वर्णाः भवन्ति वयं जानीमः। चयः षष्ठी। द्वितीयाः इत्यत्र द्वितीय इत्यस्य शब्दस्य प्रथमाविभक्तेः बहुवचनं भवति। द्वितीयः, द्वितीयौ, द्वितीयाः एवं रूपाणि भवन्ति। तीय इति प्रत्ययान्तः एषः शब्दः पूर्णार्थकश्च शब्दः भवति। शरि, शरि इति शर इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। पौष्करसादेः इति, पौष्करसादेः इति षष्ठीविभक्तेः एकवचनं भवति। पौष्करसादिः इति कश्चन आचार्यः, तस्य इति इति अव्ययं वाच्यम् इति प्रथमान्तं पदं भवति। सम्यक्। इदं किञ्चन वार्तिकम्। वार्तिकस्य अर्थः ज्ञास्यते, ततः पूर्वं व्याख्याता किमपि कथयति तत् पश्यामः। कथयति पौष्करसादिशब्दस्य चयो द्वितीयाः इत्यर्थभ्रमं वारयति। अस्तु, अस्याः अपि पङ्क्तेः पूर्वं वार्तिकस्य अर्थं सामान्येन पश्यन्तु। नाम चै प्रत्याहारस्थाः ये वर्णाः सन्ति तेषां स्थाने तत्तद्वर्गाणां ये द्वितीयवर्णाः सन्ति ते वर्णाः आगत्य तिष्ठन्ति। एवं खलु? उदाहरणे स्पष्टीभविष्यति। परन्तु चै प्रत्याहारस्थात् वर्णात् परतः शर प्रत्याहारस्थः वर्णः स्यात्। एवं खलु? तर्हि पौष्करसादेः अर्थात् पौष्करसादिः कश्चन आचार्यः व्याकरणप्रवर्तकः, तस्य आचार्यस्य मते इति वक्तव्यम् इति एकः अर्थः। अपरः अर्थः अत्र एवमपि भवितुमर्हति। नाम पौष्करसादिः यः शब्दः, पौष्करसादि यः शब्दः, तस्य पौष्करसादिशब्दे यः चै प्रत्याहारस्थः वर्णः वर्तते तस्य स्थाने तद्वर्णसम्बद्धस्य वर्गस्य द्वितीयः वर्णः भवति इत्यपि एकः अर्थः भवितुमर्हति। यथा पश्यन्तु, पौष्करसादि इत्यस्मिन् शब्दे चै प्रत्याहारस्थः वर्णः कश्चन दृश्यते वा भवद्भिः इति चेत् ककारः अस्ति, पकारोऽपि अस्ति, प्रथमः पकारोऽपि अस्ति, ककारोऽपि अस्ति। तर्हि पकारमेव स्वीकुर्वन्तु।
तर्हि अस्य पकारस्य स्थाने अस्य पवर्गस्य द्वितीयः वर्णः भवेत्। तर्हि कः भविष्यति तत्र वर्णः? फकारः। फौ इति भविष्यति। एवं खलु। द्वितीयं पश्यन्तु। द्वितीयः चै प्रत्याहारस्थः वर्णः कः? ककारः। तस्य स्थाने द्वितीयः वर्णः कवर्गस्य खकारः भविष्यति। अतः सः ककारः कवर्गस्थः। द्वितीयः अर्थात् तत्तद्वर्गस्य द्वितीयवर्णः इत्यर्थः। अन्यः कश्चन अस्ति वा चै प्रत्याहारस्थः वर्णः? रेफः चै नागच्छति। चटत् चटतौ कपै, चटत् चटतौ कपै, चटत् चटतौ कपै, कोऽपि नास्ति। एतौ द्वौ स्तः। तर्हि एवं यदि अर्थः स्वीक्रियेत तर्हि पौष्करसादि इत्यस्मिन् शब्दे यः चै, तस्य चयः स्थाने तत्तद्वर्गीयः द्वितीयः वर्णः स्यात्। परन्तु सः अर्थः दुष्टार्थः, सः नापेक्षितः। सः यदि अर्थः स्वीक्रियेत तर्हि पौष्करसादि इति शब्दः फौष्खरसादिः इति रूपेण परिवर्तितः भविष्यति। अतः एतादृशम् अनिष्टं कार्यमपि अस्माभिः पाणिनीयैः न कर्तव्यं। दुष्टं कार्यमेतत्। सम्यक्तया शब्दव्यवस्था ज्ञातव्या, अभिप्रायः ज्ञातव्यः, लक्ष्याणि सम्यक् द्रष्टव्यानि। ततः परम् एतेषां नियमानां प्रवृत्तिः तत्र कर्तव्या। फौष्खरसादिः इति न भवेत्। तदर्थं तत्र व्याख्यानं कर्तव्यं। परिभाषा अस्ति, व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणं। नाम लक्षणं दृष्ट्वा सम्यक् तत्र व्याख्यानं कर्तव्यम्। उदाहरणानि, लक्ष्याणि, अभिप्रायः, शास्त्रसङ्गतिः, सन्दर्भः, शास्त्रप्रकरणानुसारी तत्र विवेकः सर्वविधम् अस्माभिः अत्र द्रष्टव्यम् अस्ति। अतः तादृशं विवेकं करोति। इदानीं व्याख्यातुः पङ्क्तिं पश्यन्तु पुनः। पौष्करसादिशब्दस्य यः चै, तस्य चयः द्वितीयाः, नाम द्वितीयाः वर्णाः भवेयुः। एतादृशं दुष्टार्थं नावगच्छेयुः अध्येतारः, एतादृशं भ्रमं न प्राप्नुयुः। तद्भ्रममेव आदौ वारयति कः? ग्रन्थकारः। ग्रन्थकारः असामान्यः, चतुरश्च। किं पौष्करसादिराचार्यः? किं भोः, अत्र पौष्करसादिः इति कश्चन आचार्यः अस्ति। पौष्करसादि शब्दे भवन्तः एतां व्यवस्थां न जानन्तु। अयं कश्चन आचार्यः, एतन्मते एवम् एतादृशी काचित् व्यवस्था, सा च व्यवस्था उदाहरणेषु अग्रिमपाठे अस्माभिः पठिष्यते। अत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हल्सन्धिप्रकरणस्यास्य 11 पाठः एषः सम्पन्नतामगात्। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।